अर्कं चक्रगतेषु चापपरिघान् चूलम्बुशुण्डिं शिरं शङ्खं सन्दधतीं करैस्त्रिनयनां सर्वाङ्गभूषावृतां नीलास्मद्धुतिमास्य पाददशकां सेवे महाकालिकां यामास्तोत्सुपिते हरौ कमलजो हन्तुं मधुं कैटभम् अजस्त्रपरशृङ्गदेषु पुलिसं पद्यं धनुष्कुण्डिकां दण्डं शक्तिमसिं च चर्मजलजं घण्टां सुराभाजनं शूलं पाशसुदर्शने च दधतीं हस्तै प्रसन्नाननां सेवे शैलीभ्रमर्दिनीं महालक्ष्मी सरोजस्थितां घण्टाशूलहलानि शङ्खमुसले चक्रं धनुसायकम् हस्ताब्जैर्दधतीं घनान्तर्लसत्सीतां सुतुल्यां प्रभां गौरी देहसमद्भुवां त्रिजगतां आधारभूतां महापूर्वामत्र सरस्वतीं भजे सुभादित्यागिनी पूर्वामत्र सरस्वतीं भजे सुभादित्यागिनी